चतुश्चत्वारिंशः सर्गः हनूमत्सन्देशः। विशेषेण तु सुग्रीवो हनूमत्यर्थमुक्तवान् स हि तस्मिन् हरिश्रेष्ठे निश्चितार्थोऽर्थसाधने अब्रवीच्छ हनूमन्तं विक्रान्तमनिलात्मजं। सुग्रीवः परमप्रीतः प्रभुः सर्ववनोकसा न भौमो नान्तरिक्षे वा नाम्बरे नामरालये नाप्सु वा गतिसङ्गन्ते पश्यामि हरिपुङ्गवा। सासुराः सह गन्धर्वाः सनागनरदेवताः विदिताः सर्वलोकस्ते ससागरधराधराः। गतिर्वेगश्च तेजश्च लाघवञ्च महाकपे पितुस्ते सदृशं वीर मारुतस्य महात्मनः। तेजसा वापि ते भूतं समं भुवि न विद्यते तद्यथा लभ्यते सीता तत्त्वमेवोपपादय। त्वयैव हनुमन्नस्ति बलं बुद्धिः पराक्रमः देशकालानवृत्तिश्च नयश्च नयपण्डिता। ततः कार्यसमासङ्गमवगम्य हनूमति विदित्वा हनूमन्तं च चिन्तयामास राघवः। सर्वथा निश्चितार्थोऽयं हनूमतिहरीश्वरः निश्चितार्थकरश्चापि हनूमान् कार्यसाधने। तदेवं प्रस्थितस्यास्य परिज्ञातस्य कर्मभिः भर्त्रा परिगृहीतस्य ध्रुवः कार्यफलोदयः। तं समीक्ष्य महातेजा व्यवसायोत्तरं हरिं कृतार्थ इव संवृत्तः प्रहृष्टेन्द्रियमानसः। तदो तस्मै ततः प्रीतः स्वनामाङ्कोपशोभितम् अङ्गुलीयकमभिज्ञानं राजपुत्र्याः परन्तपः। अनेन त्वां हरिश्रेष्ठ चिह्नेन जनकात्मजा मत्सकाशादनुप्राप्तमनुद्विग्नानुपश्यति। व्यवसायश्च ते वीरा सत्त्वयुक्तश्च विक्रमः सुग्रीवस्य च सन्देशः सिद्धिं कथयतीव मे। स तद्गृह्य हरिश्रेष्ठः स्थाप्य मूर्ध्नि कृताञ्जलिः वन्दित्वा चरणौ चैव प्रस्थितः प्लवगोत्तमः। स तत्प्रकर्षन् हरीणां महद्बलं बभूव वीरः पवनात्मजः कपिः। कताम्बुदे व्योम्नि विशुद्धमण्डलः शशीवनक्षत्रगणोपशोभितः अतिबलमाश्रितसप्तवाहं हरिवरविक्रमविक्रमैरनल्पैः। पवनसुत यथाधिगम्यते सा जनकसुता हनुमंस्तथा कुरुष्व। इत्यार्षे श्रीमद्रामायणे वाल्मीकिये आदिकाव्ये चतुर्विंशतिसहस्रिकायां संहितायां किष्किन्धाकाण्डे हनूमत्सन्देशो नाम चतुश्चत्वारिंशः सर्गः। जानकीकान्तस्मरणं जय जय राम राम।